प्रियाः संस्कृतानुरागिणः छात्राः अद्य वयं तृतीयं पाठं डीजी भारतम् इति पठामः। डीजी भारतम्, डिजिटल इंडिया। पश्यन्तु, प्रस्तुतः पाठः डिजिटल इंडिया इत्यस्य मूलभावम् अधिकृत्य लिखितः निबन्धात्मकः पाठः अस्ति। अस्मिन् पाठे वैज्ञानिक प्रगतेः तेषां पक्षाणां चर्चा अस्ति, यत्र वयम् एकेन नोदनेन नाम क्लिक् माध्यमेन बहु किमपि साधयितुं शक्नुमः। अधुना अन्तर्जालेन इंटरनेट माध्यमेन अस्माकं जीवनं कियत् सरलं कृतम् अस्ति। वयं भौगोलिकदृष्ट्या परस्परम् अत्यन्तं निकटम् आगताः स्मः। अनेन जीवनस्य प्रत्येकं कार्यं सरलं जातम् अस्ति। एतादृशः एव भावः पाठेऽस्मिन् सरलसंस्कृतेन व्यक्ताः सन्ति। आज हम पंछी की तरह आकाश में उड़ रहे हैं, मछली की तरह पानी में तैर रहे हैं, और हम यहाँ घर पे होते हुए भी बहुतों के साथ ग्रुप चैट में इंटरनेट के माध्यम से जुड़ रहे हैं। ये सारा का सारा श्रेय विज्ञान के ऊपर जाता है, डिजिटल इंडिया के ऊपर जाता है। अद्य संपूर्ण विश्वे डिजिटल इंडिया इत्यस्य चर्चा श्रूयते। अस्य पदस्य कः भावः इति मनसि जिज्ञासा उत्पद्यते। कालपरिवर्तनेन सह मानवस्य आवश्यकता अपि परिवर्तते। प्राचीनकाले ज्ञानस्य आदानप्रदानं मौखिकम् आसीत्। विद्या तु श्रुतिपरम्परया गृह्यते स्म। अनन्तरं तालपत्रोपरि भोजपत्रोपरि च लेखनम् आरब्धं। परिवर्तने काले कर्गदस्य लेखन्याः च आविष्कारेण सर्वेषाम् एव मनोगतानां भावानां कागदोपरि लेखनं प्रारब्धम्। टङ्कणयन्त्रस्य आविष्कारेण तु लिखिता सामग्री टङ्किता सति बहुकालाय सुरक्षिता अतिष्ठत्। वैज्ञानिक प्रविधेः प्रगतियात्रा पुनरपि अग्रे गता। अद्य सर्वाणि कार्याणि संगणक नामकेन यन्त्रेण साधितानि भवन्ति। समाचारपत्राणि, पुस्तकानि च कंप्यूटर माध्यमेन पठ्यन्ते, लिख्यन्ते च। कर्गदोद्योगे वृक्षाणाम् उपयोगेन वृक्षाः कर्त्यन्ते स्म, परं संगणकस्य अधिकाधिकप्रयोगेन वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः। अनेन पर्यावरणसुरक्षायाः दिशि महान् उपकारो भविष्यति। अधुना आपणे वस्तुक्रयार्थं रूप्यकाणाम् अनिवार्यता नास्ति। डेबिट कार्ड, क्रेडिट कार्ड इत्यादिभिः सर्वत्र रूप्यकाणां स्थानं गृहीतं। वित्तकोशस्य चापि सर्वाणि कार्याणि संगणकयन्त्रेण सम्पाद्यन्ते। बहुविधाः अनुप्रयोगाः, एप्लिकेशन्, सॉफ्टवेयर मुद्राहीनाय विनिमयाय नाम कैशलेस ट्रांजैक्शन निमित्तं सहायकाः सन्ति। कुत्रापि यात्रा करणीया भवेत्, रेलयात्रापत्रस्य, वायुयानयात्रापत्रस्य च अनिवार्यता अद्य नास्ति। सर्वाणि पत्राणि अस्माकं चलदूरभाषयन्त्रे ईमेल इति स्थाने सुरक्षितानि भवन्ति, यानि सन्दर्श्य वयं सौकर्येण यात्रायाः आनन्दं गृह्णीमः। एवं चिकित्सालये अपि उपचारार्थं रूप्यकाणाम् आवश्यकता अद्य न अनुभूयते। सर्वत्र कार्ड माध्यमेन, ई-बैंक माध्यमेन च शुल्कं प्रदातुं शक्यते। तद्दिनं नातिदूरं यदा वयं हस्ते एकमात्रं
चलदूरभाषायन्त्रम् आदाय सर्वाणि कार्याणि साधयितुं समर्थाः भविष्यामः। वस्त्रपुटके रूप्यकाणाम् आवश्यकता न भविष्यति। पासबुक, चेकबुक इत्यनयोः आवश्यकता न भविष्यति। पठनार्थं पुस्तकानां, समाचारपत्राणाम् अनिवार्यता समाप्तप्राया भविष्यति। लेखनार्थम् अभ्यासपुस्तिकायाः, कर्गदस्य वा नूतनज्ञानान्वेषणार्थं शब्दकोशस्यापि आवश्यकता न भविष्यति। अपरिचितमार्गस्य ज्ञानार्थं मार्गदर्शकस्य मानचित्रस्य आवश्यकतायाः अनुभूतिः अपि न भविष्यति। एतत् सर्वम् एकैनेव यन्त्रेण कर्तुं शक्यते। शाकादिक्रयार्थं, फलक्रयार्थं, विश्रामगृहेषु कक्षं सुनिश्चितं कर्तुं, चिकित्सालये शुल्कं प्रदातुं, किं बहुना दानमपि दातुं चलदूरभाषयन्त्रम् एव अलम्। डिजिभारतमिति अस्यां दिशि वयं भारतीयाः द्रुतगत्या अग्रे सरामः। छात्राः, अद्य सम्पूर्णविश्वे डिजिटल इंडिया इत्यस्य चर्चा श्रूयते। डिजिटल इंडिया अस्य पदस्य कः भावः इति मनसि जिज्ञासा भवति। अद्य नाम वर्तमान समये, अद्यत्वे, आजकल संपूर्ण देशे नाम समग्र संसारे, संपूर्ण विश्वे नाम समग्र संसारे इति धनस्य इत्यस्य एवं अस्य नाम एतस्य पदस्य, कस्य पदस्य, एतस्य शब्दस्य कः नाम कः भावः। भावः इत्यस्य अर्थः तात्पर्यः। मनसि, मनसि इति सकारान्त नपुंसकलिङ्ग शब्दस्य सप्तमी विभक्तेः एकवचनं रूपं भवति मनसि इति। मनसि, चित्ते, चित्ते इति बुद्धौ। जिज्ञासा, जिज्ञासा नाम ज्ञातुम् इच्छा। पिपासा, पातुम् इच्छा। भोक्तुम् इच्छा, बुभुक्षा। गन्तुम् इच्छा, जिगमीषा। एवं ज्ञातुम् इच्छा, जिज्ञासा। उत्पद्यते, उत्पद्यते नाम उत्पन्ना भवति। उत् इति उपसर्गः पदधातु अस्ति लट् लकारे। अग्रे पश्यन्तु। श्रूयते इति नाम अर्थात् श्रुतं भवति। का श्रूयते? चर्चा श्रूयते। कस्य चर्चा श्रूयते? डिजिटल इंडिया इत्यस्य चर्चा श्रूयते। डिजिटल इंडिया इत्यस्य चर्चा कुत्र श्रूयते? डिजिटल इंडिया इत्यस्य चर्चा संपूर्ण विश्वे श्रूयते। उत्पद्यते अर्थात् उत्पन्ना भवति। का उत्पद्यते? जिज्ञासा उत्पद्यते। कुत्र जिज्ञासा उत्पद्यते? मनसि जिज्ञासा उत्पद्यते। मनसि कीदृशी जिज्ञासा उत्पद्यते? मनसि, मनसि कः भावः, कः भावः इति जिज्ञासा उत्पद्यते। मनसि कस्य कः भावः इति जिज्ञासा उत्पद्यते? मनसि अस्य पदस्य नाम डिजिटल इंडिया इत्यस्य। अग्रे काल परिवर्तनेन सह मानवस्य आवश्यकता अपि परिवर्तते। प्राचीन काले ज्ञानस्य आदानप्रदानं मौखिकम् आसीत्। विद्या श्रुति परंपरया गृह्यते स्म। काल परिवर्तनेन नाम समय परिवर्तनेन, समयस्य परिवर्तनं भवति। चक्रवत् परिवर्तते समयः, कालः। सः नाम सार्धं, साकम् इति। मानवस्य नाम मनुष्यस्य, जनस्य आवश्यकता, आवश्यकता नाम अपेक्षा। अपि, अपि नाम अव्ययम्। अहं हिंदीं जानामि, संस्कृतम् अपि जानामि। अहं दुग्धं पिबामि, जलम् अपि पिबामि। एवं परिवर्त्यते नाम परिवर्तनं भवति। प्राचीन काले नाम पुरातन काले, प्राक् ज्ञानस्य नाम विद्यायाः, सूचनायाः
आदान प्रदानं नाम ग्रहणं दानं च मौखिकं वाचिकम् इति मौखिकं मुखेन मौखिकं वाचिकम् इति आसीत् भवति स्म। आसीत् अत्र कः लकारः सम्यक् स्मरन्तु। अत्र लकारः लङ् लकारः अतीतकालः भूतकालः इति। विद्या नाम शिक्षा च राम लक्ष्मण च राम लक्ष्मण सीता च वनं गच्छन्ति च। एवं श्रुति परंपरया नाम श्रवण माध्यमेन गृह्यते नाम स्वीक्रियते। गृह्यते नाम ग्रह धातु अस्ति लट् लकारे स्वीक्रियते इति अर्थः। पुनः अग्रे पश्यन्तु। परिवर्त्यते अर्थात् परिवर्तन भवति। का परिवर्त्यते? आवश्यकता परिवर्त्यते। कस्य आवश्यकता परिवर्त्यते? मानवस्य आवश्यकता परिवर्तते। मानवस्य आवश्यकता केन सह परिवर्तते? मानवस्य आवश्यकता काल परिवर्तनेन सह परिवर्त्यते। मौखिकम् आसीत् अर्थात् मौखिकं भवति स्म। किं मौखिकम् आसीत्? आदान प्रदान मौखिकम् आसीत्। कस्य आदान प्रदान मौखिकम् आसीत्? ज्ञानस्य आदान प्रदान मौखिकम् आसीत्। कदा ज्ञानस्य आदान प्रदान मौखिकम् आसीत्? प्राचीन काले ज्ञानस्य आदान प्रदान मौखिकम् आसीत्। गृह्यते स्म अर्थात् स्वीक्रियते स्म। का गृह्यते स्म? विद्या गृह्यते स्म। कथं विद्या गृह्यते स्म? विद्या श्रुति परंपरया गृह्यते स्म। श्रुति परंपरया। अनन्तरं तालपत्रोपरि भोजपत्रोपरि च लेखनकार्यम् आरब्धम्। परिवर्तनी काले कर्गदस्य लेखन्यः च आविष्कारेण सर्वेषामेव मनोगतानां भावानां कर्गदोपरि लेखनं प्रारब्धम्। अनन्तरं नाम पश्चात् तालपत्रोपरि तालपत्रस्य उपरि भोजपत्रोपरि भोजपत्रस्य उपरि चित्रं द्रष्टुं शक्नुवन्ति। लेखनकार्यं नाम लेखनस्य कार्यम् आरब्धम् आरम्भः कृतः। परिवर्तनी नाम आगामिनी एवं परिवर्तनी आगामिनी। काले समये कर्गदस्य लेखनपत्रस्य लेखन्याः नाम कलमस्य आविष्कारेण अपूर्ववस्तु निर्माणेन सर्वेषां समस्थानाम् एव नाम निश्चयं सत्यम् एव जयते। एवं मनोगतानां नाम मनसि उत्पन्नानां भावानां नाम विचाराणां कर्गदोपरि कर्गदस्य उपरि लेखनं नाम लेखनकार्यं प्रारब्धं नाम प्रारम्भः अभवत्। आरम्भः कृतः इति। किम् आरब्धं? लेखनकार्यम् आरब्धं। कुत्र लेखनकार्यम् आरब्धं? तालुपत्रोपरि भोजपत्रोपरि च लेखनकार्यम् आरब्धं। कदा तालुपत्रोपरि भोजपत्रोपरि च लेखनकार्यम् आरब्धम्? अनन्तरं तालुपत्रोपरि भोजपत्रोपरि च लेखनकार्यम् आरब्धम्। प्रारब्धं नाम प्रारम्भः कृतः। किं प्रारब्धं? लेखनं प्रारब्धं। कुत्र लेखनं प्रारब्धं? कागदोपरि लेखनं प्रारब्धं। कागदोपरि केषां लेखनं प्रारब्धं? कागदोपरि भावानां लेखनम् आरब्धं। कागदोपरि कीदृशानां भावानां लेखनं प्रारब्धं? कागदोपरि मनोगतानां भावानां लेखनं प्रारब्धम्। एवं कागदोपरि सर्वेषां मनोगतानां भावानां लेखनं प्रारब्धम्। केन कागदोपरि सर्वेषाम् एव मनोगतानां भावानां लेखनं प्रारब्धम्? आविष्कारेण। कस्य आविष्कारेण? कर्गदस्य लेखन्याः च आविष्कारेण। कदा? नाम परिवर्तिनी काले कर्गदस्य लेखन्याः च आविष्कारेण कर्गदोपरि सर्वेषां मनोगतानां भावानां लेखनं प्रारब्धम्। अग्रे पश्यन्तु। टङ्कणयन्त्रस्य
आविष्कारेण तु लिखिता सामग्री टंकिता सति बहुकालाय सुरक्षिता अतिष्ठत्। टंकन यंत्रस्य नाम संगणकस्य लैपटॉप कंप्यूटर तु लिखिता नाम लिखित रूपा सामग्री विषयः टंकिता नाम अंकिता टंकणम् इति सती नाम जायमाना बहुकालाय नाम चिरकालाय सुरक्षिता सुरक्षिता नाम रक्षिता अतिष्ठत् अतिष्ठत् नाम जाता। एवं अग्रे पश्यन्तु का अतिष्ठत् सामग्री अतिष्ठत् कीदृशी सामग्री अतिष्ठत् लिखिता सामग्री अतिष्ठत् लिखिता सामग्री कथम अतिष्ठत् लिखिता सामग्री बहुकालाय सुरक्षिता अतिष्ठत् लिखिता सामग्री कीदृशी सति बहुकालाय अतिष्ठत् लिखिता सामग्री टंकिता सति बहुकालाय सुरक्षिता अतिष्ठत्। केन लिखिता सामग्री आविष्कारेण तु लिखिता सामग्री कस्य आविष्कारेण लिखिता सामग्री टंकन यंत्रस्य आविष्कारेण लिखिता सामग्री टंकिता सति बहुकालाय सुरक्षिता अतिष्ठत्। वैज्ञानिक प्रविधेः प्रगति यात्रा पुनरपि अग्रे गता अद्य सर्वाणि कार्याणि संगणक नामकेन यंत्रेण साधितानि भवन्ति। सत्यं खलु वैज्ञानिक प्रविधेः नाम वैज्ञानिक पद्धतेः प्रगति यात्रा विकास यात्रा पुनरपि नाम इतोपि अग्रे नाम पूर्वतः अग्रे गता नाम वर्धिता अद्य नाम अद्यत्वे सर्वाणि समग्राणि संगणक नामकेन संगणक संज्ञकेन यंत्रेण उपकरणेन साधितानि नाम संपादितानि भवन्ति नाम जायन्ते। गता नाम वर्धिता कुत्र गता अग्रे गता कथम अग्रे गता पुनरपि अग्रे गता का पुनरपि अग्रे गता प्रगति यात्रा पुनरपि अग्रे गता कस्य प्रगति यात्रा पुनरपि अग्रे गता वैज्ञानिक प्रविधेः प्रगति यात्रा पुनरपि अग्रे गता साधितानि भवन्ति अर्थात् संपादितानि भवन्ति। कानि साधितानि भवन्ति सर्वाणि कार्याणि साधितानि भवन्ति। सर्वाणि कार्याणि केन साधितानि भवन्ति सर्वाणि कार्याणि यंत्रेण साधितानि भवन्ति। सर्वाणि कार्याणि संगणक नामकेन यंत्रेण साधितानि भवन्ति। समाचारपत्राणि पुस्तकानि च कंप्यूटर माध्यमेन पठ्यन्ते लिख्यन्ते च। कर्गदोपरि वृक्षाणाम् उपयोगेन वृक्षाः कर्त्यन्ते स्म। समाचारपत्राणि नाम वार्तापत्राणि पुस्तकानि नाम ग्रन्थाः कंप्यूटर माध्यमेन नाम संगणक माध्यमेन पठ्यन्ते अधीयन्ते इति। लिख्यन्ते नाम लिखितानि भवन्ति लिखितानि भवन्ति। कर्गदोद्योगे नाम कर्गदस्य उद्योगे वृक्षाणाम् वृक्षाणाम् इत्युक्ते पादपानाम् उपयोगेन नाम प्रयोगेन वृक्षाः नाम पादपाः पुनः कर्त्यन्ते कर्तिताः भवन्ति। पठ्यन्ते अर्थात पठितानि भवन्ति लिख्यन्ते अर्थात लिखितानि भवन्ति। तर्हि कानि पठ्यन्ते लिख्यन्ते च समाचारपत्राणि पुस्तकानि च पठ्यन्ते लिख्यन्ते च। समाचारपत्राणि पुस्तकानि च केन पठ्यन्ते लिख्यन्ते च कंप्यूटर माध्यमेन पठ्यन्ते लिख्यन्ते च। कर्त्यन्ते स्म अर्थात कर्तिताः भवन्ति स्म। के कर्त्यन्ते वृक्षाः कर्त्यन्ते। केन वृक्षाः कर्त्यन्ते उपयोगेन। केषाम् उपयोगेन वृक्षाः कर्त्यन्ते
वृक्षाणाम् उपयोगेन वृक्षाः कर्त्यन्ते। कुत्र वृक्षाणाम् उपयोगेन वृक्षाः कर्तन्ते? कागदोद्योगे वृक्षाणाम् उपयोगेन वृक्षाः कर्त्यन्ते। परं संगणकयन्त्रस्य अधिकाधिकप्रयोगेन वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः। परन्तु संगणकस्य नाम संगणकयन्त्रस्य अधिकाधिकप्रयोगेन अत्यधिक उपयोगेन वृक्षाणां नाम पादपानां कर्तने छेदने वृक्षाणां छेदने न्यूनता नाम अल्पता भविष्यति इति एवं विश्वासः। का भविष्यति इति विश्वासः? न्यूनता भविष्यति विश्वासः। कुत्र न्यूनता भविष्यति? कर्तने न्यूनता भविष्यति। केषां कर्तने न्यूनता भविष्यति इति विश्वासः? वृक्षाणां कर्तने। केन कारणेन वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः अस्ति? अधिकाधिकप्रयोगेन। कस्य अधिकाधिकप्रयोगेन वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः? संगणकस्य अधिकाधिकप्रयोगेन वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः। अनेन पर्यावरण सुरक्षायाः दिशि महान् उपकारो भविष्यति। अनेन नाम एतेन संगणकस्य अधिकप्रयोगेन पर्यावरण सुरक्षायाः नाम पर्यावरणस्य रक्षणाय पर्यावरण रक्षणाय दिशायां तस्मिन् क्षेत्रे महान् नाम अत्यधिकः उपकारः नाम लाभः भविष्यति नाम शेत्स्यति भविष्यति। कः भविष्यति? उपकारः भविष्यति। कीदृशः उपकारः? महान् उपकारः। कुत्र महान् उपकारः? पर्यावरण सुरक्षायाः दिशि महान् उपकारः। केन पर्यावरण सुरक्षायाः दिशि महान् उपकारः भविष्यति? अनेन संगणकस्य अधिक उपयोगेन पर्यावरणस्य सुरक्षायाः दिशि महान् उपकारः भविष्यति। अस्तु, पुनः अस्य द्वितीयं भागं पठामः।